नमस्ते। Yes, speak continue. सुबस्तानी श्लोक। प्रत्यहं प्रत्यवेक्षेत नरश्चरतिमात्मनः किन्नु मे पशुभिस्तुल्यं किन्नु सत्पुरुषैरति नाहि प्राणात् प्रियतरं लोके किञ्चन विद्यते तस्मादयं नरः कुर्यात् यतात्मनि तथात्परे यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोतु किं लोचनाभिर्विहीनस्य दर्पणः किं करिष्यति आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः नास्तुद्यामसमो बन्धु कृत्वायं नावसीदति विधेयति यदि भानुः पक्षिमे दिग्विगाहे प्रचलति यदि पद्मं सीततां याति वह्निः विद्या ददाति विनयं विनयाद्यादि पात्रतां पात्रत्वादनमाप्नोति यदा न तथा परे. Thank you.